स्टार्ट। दशकं 30। चक्रेण संयति हतोऽपि बलिर्महात्मा शुक्रेण जीविततनौ क्रतुवर्धितोष्म विक्रान्तिमान् भयनिलीनसुरां त्रिलोकीं चक्रे वशे स तव चक्रमुखादभीतः पुत्रार्तिदर्शनवशात् अतिथिर्विषण्णा तं काश्यपं निजपतिं शरणं प्रपन्ना त्वत्पूजनं तदुदितं हि पयोव्रताख्यं साद्वादशाहमचरत् त्वयि भक्तिपूर्णा तस्यावधौ त्वयि निलीनमतेरमुष्याः श्यामश्चतुर्भुजवपुः स्वयमाविरासीः नम्रां च तामिह भवत्तनयो भवेयं गोप्यम् अधीक्षणमिते प्रलपन्नयासीः त्वं काश्यपे तपसि सन्निधत्तदानीं प्राप्तोऽसि गर्भमदिते प्रणुतो विधात्रा प्रासूत च प्रकटवैष्णवदिव्यरूपं साद्वादशी श्रवणपुण्यदिने भवन्तं पुण्याश्रमं तमभिवर्षति पुष्पवर्षैः हर्षाकुले सुरगुणे कृततूर्यघोषे बद्ध्वाञ्जलिं जय जयेति नुत पितृभ्यां त्वं तत्क्षणे पटुतमं वटुरूपमादाः तावत् प्रजापतिमुखैरुपनीयमौञ्जीदण्डाजिनाक्ष वलयादिभिरच्यमानः देदीप्यमानवपुरीशकृताग्निकार्यः त्वं प्रास्थिता बलिगृहं प्रकृताश्वमेधं गात्रेण भाविमहिमोचितगौरवं प्राग् व्यावृण्वतेव धरणीं चलयन्नयासीः छत्रं परोष्मतिरणार्धमिवाददानः दण्डं च दानवजनेष्विव सन्निधातुं तां नर्मदोत्तरतटे हयमेधशालाम् आसेदुषि त्वयि रुचा तव रुद्धनेत्रैः भास्वान् किमेष दहनोऽनुसनत्कुमारः योगीनुकोऽयमिति शुक्रमुखैष शङ्क्ये आनीतमाशु भृगुभिर्महसाभिभूतैः त्वां रम्यरूपमसुरपुलकावृताङ्गः भक्त्या समेत्य सुकृती परिनिज्य पादो तत्तोऽयमन्वधृतमूर्धनि तीर्थतीर्थं प्रह्लादवंशजतया क्रतुभिर्द्विजेषु विश्वासतोऽनुतदिदं दिदिचोऽपि लेभे यत्ते पदाम्बुगिरिशस्य शिरोभिलाल्यं सत्वं विभो गुरुपुरालय पालयेथाः।